गंधत्वारांबराधरसां नित्यपुट्टां कलीसनीं ईश्वरीं सर्वभूतानां तामिह पक्वये श्रियं स्वाहा महत्तामाकोतिं वाचः सत्यमसीमहे पशूनां रूपमन्नस्य मयि श्रीश्रेतां यशः स्वाहा कर्दमेन प्रजा भूत्वा मयि सम्भव कर्दम श्रियं वासे मे कुले मातरं पद्ममालिनीं स्वाहा आपस्रजन्तु स्निग्धानि च कलेतपसमे गृहे नित्यदेवीं मातरं श्रियं वासे मे कुले स्वाहा आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां मृणमयीं लक्ष्मीं जातवेदो महावः स्वाहा आर्द्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां मृणमयीं लक्ष्मीं जातवेदो महावः स्वाहा तां वः जातवेदो लक्ष्मीं मनमगामिनीं यस्यां हिरण्यं प्रहोतं गावो दास्यो स्वान् विन्देयं पुरुषाणां स्वाहा यस्य